श्रीगणेशाय नमः। अथ श्री शनिवज्रपञ्जरकवचम्। ॐ अस्य श्री शनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः। श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः। ध्यानम् नीलाम्बरो नीलवपुः किरीटी गिध्रस्थितस्त्रास करो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्ना सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु शितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इति एतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययश्जन्मद्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इति एतत् कवचं दिव्यं शौरैर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। ॐ शनैश्चरः स्वधाकारे छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च। ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः। राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः। कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम्। आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले। भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत्। जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः
विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहु करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थान गतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः ध्यानं नीलाम्बरो नीलवपुः किरीटी गिद्धस्थितस्त्रास करो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यादवरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु शितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इति एतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययस्जन्मद्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इति एतत् कवचं दिव्यं सौरैर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च
वाप्स्वन्तर्दशासु च। ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः। कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत्। जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम्। उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वे निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहु करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान्। स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थान् गतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः। ध्यानं नीलाम्बरो नीलवपुः किरीटी गिद्धस्थितस्त्रास करो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्न सदा मम स्याद वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वा मृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु शितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इति एतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा
प्रेतो भवति सूर्यजः व्ययजन्म द्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रेतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इति एतत् कवचं दिव्यं शौरैर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः ॐ शनैश्चरः स्वधाकारे छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहु करालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः ध्यानं नीलाम्बरो नीलवपुः किरीटी गिद्धस्थितस्त्रास करो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्न सदा मम स्यादवरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं
सर्वसौभाग्यदायकम्। ॐ शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करो पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पातु शितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इति एतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययश्जन्मद्वितीयस्तु मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इति एतत् कवचं दिव्यं शौरैर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। ॐ शनैश्चरः स्वधाकारे छायाभूः सूर्यनन्दनः। मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युते। द्वादशस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः। तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च। ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः। राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः। कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं। सर्वरोगप्रशमनं विषभीतिहरं परं। सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम्। आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषज्वाले भयाननः। सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले। भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः। द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत्। जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां। नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः। विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात्। तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम्। उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम्। सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहु करालवदन रविचन्द्रभयङ्कर। तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजित। सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन् वरदायक। गरलातिगरलास्य गदान्मे नाशयाखिलान्। स्वरभानो सर्पवदन सुधाकर विमर्दन। सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहु
दुष्टस्थान गतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः। ध्यानं नीलाम्बरो नीलवपुः किरीटी गिद्धस्थितस्त्रास करो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यादवरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु शितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इति एतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययस्जन्मद्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इति एतत् कवचं दिव्यं सौरैर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। ॐ शनैश्चरः स्वधाकारी छायाभू सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते। द्वादशस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च। ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः। कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले। भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि
नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् ध्यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहु करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्व पूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलाश्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थान् गतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः ध्यानं नीलाम्बरो नीलवपुः किरीटी गिद्धस्थितस्त्रास करो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्न सदा मम स्याद वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वा मृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु शितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इति एतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययस्जन्मद्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इति एतत् कवचं दिव्यं शौरैर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः ॐ शनैश्चरः स्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते
द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान् आज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् ध्यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहु करालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थान् गतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः।